नमस्कारः। अद्य ज्योतिषगणितस्य स्नातकोत्तर पाठ्यक्रमेऽस्मिन् भवतां समेषां छात्राणां मित्राणां च हृदयेन स्वागतं व्याहरामि। अद्यतनीयः यः खलु पाठः वा पाठस्य शीर्षकः वर्तते स वर्तते अष्टमः पाठः मुञ्जालः आर्यभट्टद्वितीयश्च। एवञ्च यत् खलु पत्रं वर्तते तद्वर्तते षोडशः पत्रं ज्योतिषशास्त्रेतिहासः स्वशास्त्रीयनिबन्धश्च। यथा मया कथ्यते यत् कस्यापि कार्यस्य वा पाठस्य कानिचित् उद्देश्यानि भवन्ति। यथोक्तमपि वर्तते यत् प्रयोजनम् अनुद्दिश्य मन्दोऽपि न प्रवर्तते। अर्थात् प्रयोजनं विना कोऽपि मन्दधियोऽपि जनः वा मूढोऽपि जनः न कस्मिन्नपि कार्ये प्रवर्तितो भवति। तर्हि वयं सुबुद्धाः दैवज्ञाः कथम् उद्देश्यं विना कस्मिन्नपि कार्ये उद्यतो भविष्यामः। अतः पाठस्य अध्ययनात् पूर्वम् उद्देश्यानां ज्ञानम् अवश्यमेव कर्तव्यम्। तत्र पाठस्यास्य निम्नलिखितानि वा बहूनि उद्देश्यानि सन्ति। पश्यन्तु तावत् वस्तुतः यः खलु पाठः पठिष्यति स तु मुञ्जालस्य परिचयः दातुं समर्थो भविष्यति। अर्थात् आचार्य मुञ्जालः कः आसीत्, तस्य पितुः नाम किं, तेन के ग्रन्थाः रचिताः, अनेनैव प्रकारेण तस्य स्थानं किम् आसीत् वा कुत्र आसीत्। अर्थात् आचार्यमुञ्जालविषये समेषां प्रश्नानामपि उत्तरं दातुं समर्थो भविष्यति। अतः तदनन्तरं यत् खलु अपरम् उद्देश्यं वर्तते तद्वर्तते तस्य ग्रन्थस्य अर्थात् लघुमानसस्य वक्तुं शक्यते यत् संक्षिप्तरूपेण परिचय दातुं समर्थो भविष्यति। अर्थात् लघुमानसग्रन्थे के अध्यायाः सन्ति, के अधिकाराः सन्ति, तेषु अधिकारेषु के वर्णविषयाः सन्ति। यथा मध्यमाधिकारः चेत् वर्तते तदा मध्यमाधिकारे के विषयाः सन्ति, चेत् अस्पष्टाधिकारः वर्तते तदा अस्पष्टाधिकारे के विषयाः सन्ति। अनेन प्रकारेण लघुमानसग्रन्थस्य संक्षिप्तपरिचयः दातुं समर्थो भविष्यति। पुनः यत् खलु अपरम् उद्देश्यं वर्तते यत् आर्यभट्टद्वितीयस्य परिचयः दातुं प्रवीणः कुशलो भविष्यति। वस्तुतः अस्मिन्नेव ज्योतिषशास्त्रस्य शास्त्राणां वा दैवज्ञानां क्रमे आर्यभट्टप्रथम आर्यभट्टद्वितीय अनयोः नाम्नः समागच्छति। तत्र आर्यभट्टप्रथमः यः आसीत् स आसीत् तत्र आर्यभट्टीयस्य कर्ता। तेनोक्तं यत् आर्यभट्टस्त्रीणि गतति गणितं कालक्रियागोलं। तदनन्तरम् आर्यभट्टद्वितीयम् अभवत्। अस्मिन् स्थाने तस्यैव चर्चा वर्तते। तस्य ग्रन्थस्य महासिद्धान्तस्य परिचयः दातुं यः खलु पाठः पठिष्यति तस्य वर्णविषयाणामपि प्रतिपादने दक्षः कुशलो भविष्यति। यत् खलु अपरं वैशिष्ट्यं वर्तते, उद्देश्यमपि वर्तते वा, तत्र वैशिष्ट्यं वर्तते ग्रन्थस्यास्य। अर्थात् अत्र वर्णानां ज्ञानं क ट प आदि पद्धत्या वर्णितं वर्तते। अतः वर्णानां केन प्रकारेण ज्ञानं करणीयम् अक्षरमाध्यमेन वा भविष्ये चेत् इच्छा वर्तते ग्रन्थनिर्माणस्य, तर्हि कथं सारल्येन विस्तृतानां संख्यानां निर्वचनं संक्षिप्तेन भवेत्, तस्यापि ज्ञाने प्रतिपादने वा समर्थः भविष्यति यः खलु पाठः पठिष्यति। अत्र किञ्चित् विचार्यते वा व्याख्यायते मया आचार्यमुञ्जालस्य विषये। आचार्यमुञ्जालः वस्तुतः भारद्वाजगोत्रीयः आसीत्। अयं ब्रह्मगुप्तसदृशः स्वतन्त्रविचारकः आसीत्। शङ्करबालकृष्णः तस्य कालः तत्र 5450 शकाब्दं वर्तते इति स्वीकरोति। पण्डितसुधाकरद्विवेदी महाभागः स्वकीये गणकतरङ्गिणी ग्रन्थे अस्य कालं तत्र 84 शकाब्दं लिखितवान्। अस्याधारः कोलब्रुक् महोदयस्य मतं वर्तते, किन्तु तु अन्ये विद्वांसः तर्कपूर्वकं कोलब्रुक् महोदयस्य मतं निरसितवान्।
प्रायः सर्वे विद्वांसाः तत्र 84 अधिक 5 शताब्दं मुञ्जालस्य स्थितिकालं स्वीकुर्वन्ति। तत्र मुञ्जालस्य का च रचना वर्तते चेद् अस्य प्रसङ्गे यदा विचार्यते तदा लघुमानसमुञ्जालस्य प्रसिद्धा रचना वर्तते। इदमपि मतं दृश्यते यत् मनुः बृहन्मानससंज्ञकं कर्णग्रन्थं रचितवान्। तम् अधिकृत्य वा तं ग्रन्थम् अधिकृत्य मुञ्जालः संक्षिप्तरूपेण कर्णग्रन्थं लघुमानसं प्रणीतवान्। भास्कराचार्यः मुञ्जालस्य एकं स्मरणं वा श्लोकं स्वीकरोति यद् विश्वोत्क्रान्तिवलयोः सम्पातः क्रान्तिपातः स्यात् तद्भगणाः सौरोक्ता व्यस्तात् अयुतत्रयं कल्पे अयनचलनं यदुक्तं मुञ्जालाद्यैः स एवायं तच्छेपात् भगणः कल्पे तत्र गोङ्गर्तुनन्द गोचन्द्राः तत्संज्ञान्तं पातं छिप्त्वा खेटे यमः साध्यः तत्र क्रान्तिवशाच्चरभुदयात् चरदल लग्नगाम एतः क्षेप्यः। मुञ्जालः एतत् सर्वं कथयति यत् उत्तरतो याम्यदिशं याम्यान्तात् तदनु सौम्यदिग्भागं तत्र परिसरतां गगनसदां चलन किंचित भवेदुपमे तत्र विसुवद अपममंडल संपाते प्राचीमेषादिः पश्चात्तुलादिरनयोः अपक्रमासंभवः प्रोक्तः। राशित्रयान्तरेष्मात् कर्कादिरनुक्रमान् मृगादिश्च तत्र परमाक्रान्तिर्जिनभागमिता अथ तत्रैव निर्दिष्टो यनसन्धिश्च चलनं तत्रैव संभवति तद्भगणाः कल्पेस्युर्गोरसगोङ्कचन्द्रमिताः। तत्र लघुमानसस्य परिचयः आचार्य ब्रह्मगुप्तः तत्र आर्यभट्टद्वितीयः स्वयमेव कथयति यत् मुञ्जालः स्वग्रन्थस्य परिचयम् एवं प्रतिपादयति यत् मानसाख्यं ग्रहज्ञानं श्लोकषष्ठ्या मया कृतं भवन्त्यत्राशयो भाजः प्रतिकञ्चुककारिणः। अनेन प्रकारेण अस्य श्लोकस्य तात्पर्यमस्ति यत् ग्रहाणां ज्ञानार्थं मुञ्जालः षष्ठीश्लोकयुक्तं तत्र मानससंज्ञकं ग्रन्थं प्रणीतवान्। अपि च प्रकाशादित्यवत् ख्यातो भारद्वाजो द्विजोत्तमः लघुपूर्वं स्फुटोपायं वक्षे अन्यलघुमानसम्। अर्थात् सूर्यस्य प्रकाश इव प्रसिद्धः भारद्वाज गोत्रीयः श्रेष्ठब्राह्मणः मुञ्जालः लघुमानससंज्ञकं ग्रन्थं करोति। अस्मिन् ग्रन्थे 8 अधिकाराः सन्ति यथा मध्यमाधिकारः, स्पष्टाधिकारः, तिथ्यधिकारः, त्रिप्रश्नाधिकारः, सूर्यग्रहणाधिकारः, ग्रहयुक्ताधिकारः, चन्द्रग्रहणाधिकारः, शृङ्गोन्नतिसंज्ञकाः। संक्षेपेण अस्य परिचयः अत्र मया समुपस्थाप्यते। यत् मध्यमाधिकारः यः खलु अधिकारः वर्तते स वर्तते तत्र मध्यमाधिकारे ग्रहाणां भगणाः पठिताः सन्ति। अहर्गणानयनमपि प्रतिपादितं वर्तते। तत्र भूपरिधिमानं व्यासादीनाम् आनयनमपि प्रतिपादितं वर्तते। देशान्तरप्रभृतिसंस्काराणामपि वर्णनं वर्तते। अनेन प्रकारेण मध्यमाधिकारे कल्पकुदिनैः कल्पीयग्रहभगणाः तदा अहर्गणेन किमिति इत्यनेन मध्यमग्रहस्य आनयनं प्रतिपादितं वर्तते। तदनन्तरं यः खलु अधिकारः वर्तते स वर्तते अस्पष्टाधिकारः। अस्पष्टाधिकारे अस्पष्टग्रहस्य आनयनस्य प्रक्रिया वर्णिता वर्तते। वस्तुतः अस्पष्टाधिकारे प्रथमं तावत् ज्यासाधनं, ज्यातः धनुः साधनं, तत्र ग्रहाणां स्फुटा परिधि, तत्र परिधिपदेन निचोच्चपरिधि ज्ञायते। निचोच्चपरिधिः वर्तते, तथा च मन्दफलस्य चर्चा वर्तते, शीघ्रफलस्य चर्चा वर्तते। अनेन प्रकारेण तद् विविधसंस्काराणामपि वर्णनम् आचार्येण कृतमस्ति मुञ्जालेन। तत्र वर्तते तिथ्यधिकारः, अर्थात् अस्फुटसूर्यचन्द्रेण तिथ्यादीनां साधनं भवति। अतः तदनन्तरं तेन तिथ्यधिकारस्य प्रणयनं कृतं। तदनन्तरं वर्तते यः खलु अधिकारः वर्तते त्रिप्रश्नाधिकारः। त्रिप्रश्नाधिकारः
दिग्देशकालैः सहितः वर्तते। अर्थात अत्र अस्मिन् अधिकारे दिक्सम्बन्धी प्रश्नाः सन्ति, देशसम्बन्धी प्रश्नाः सन्ति वा कालसम्बन्धी प्रश्नाः सन्ति। अर्थात केन प्रकारेण सूक्ष्म दिक् साधयेत्, केन प्रकारेण तत्र ग्रहाणाम् आनयनं भवेत्, केन प्रकारेण छाया इत्यस्य साधनं भवेत्, केन प्रकारेण कालस्य ज्ञानं भवेत्, केन प्रकारेण अक्षांश प्रभृति अष्टगोलीय क्षेत्राणां प्रतिपादनं भवेत् इत्यादिकानां विविधविषयाणां विशदविवेचनं वर्तते। तदनन्तरं वर्तते यः खलु अधिकारः वर्तते स वर्तते सूर्यग्रहणाधिकारः। वस्तुतः मया उक्तं वर्तते यत् गृह्यते अनेनेति व्युत्पत्त्या ग्रहणशब्दस्योत्पत्तिर्जायते। अर्थात चेत् कोऽपि ग्राहकः ग्राह्यं गृह्णाति तदेव ग्रहणं ज्ञेयम्। अत्र सूर्यग्रहणे किं भवति, तत्र ग्राह्यत्वेन सूर्यः भवति एवञ्च ग्राहकत्वेन सूर्यस्तिष्ठति। अतः चेत् चन्द्रः सूर्यम् आच्छादयति तदा सूर्यस्य अदर्शनं संजायते, एवञ्च सूर्यस्य अदर्शनात् सूर्यग्रहणम् इति कथ्यते। अतः अस्मिन् अधिकारे सूर्यग्रहणसाधनानि यानि च साधनार्थं यानि च उपकरणानि सन्ति तेषां प्रतिपादनं तत्र तेषां विशदविवेचनं वर्तते अधिकारेऽस्मिन्। ततः यः खलु अधिकारः वर्तते ग्रहयुत्यधिकारः। अस्मिन् अधिकारे ग्रहाणां युतिः अर्थात चेत् कोऽपि ग्रहः सूर्येण सह आगच्छति तर्हि तस्य अस्तित्वं भवति, यः खलु ग्रहः चन्द्रेण सह आगच्छति तस्य समागमः भवति। एवञ्च सूर्यचन्द्रातिरिक्त ये पञ्चताराग्रहाः सन्ति चेत् तेषाम् अन्योन्येन सह समागमः भवति तर्हि तेषां युतिः इति कथ्यते। तदनन्तरं वर्तते चन्द्रग्रहणाधिकारः। सूर्यग्रहणवत् अत्रैव अस्मिन्नपि अधिकारे चन्द्रग्रहणसाधनार्थं यानि च उपकरणानि सन्ति तेषाम् अपि प्रतिपादनं वर्तते। अर्थात चन्द्रग्रहणे कानि कानि च उपकरणानि सन्ति, अर्थात ग्रहाणां गणनार्थं तत्र सर इत्यस्य साधनं भवति। तदनन्तरं च सराद अनन्तरं बिम्बस्य साधनं भवति तथा अङ्गुलबिम्बस्य साधनं भवति इत्यादिकानां विविधविषयाणां साधनम् अस्मिन् अध्याये क्रियते। तथा च अध्यायेऽस्मिन् वा अध्यायान्ते तत्र ग्रहणस्य स्थित्यादीनां वर्णनं वर्तते। अर्थात स्थितिसाधनं कथं भवेत्, स्पर्शसाधनं कथं भवेत्, मोक्षादीनां साधनं कथं भवेत्। तदनन्तरं वर्तते शृङ्गोन्नत्यधिकारः। अयम् अधिकारः तत्र अधिकारेषु शिरमौर्यरूपेण तिष्ठति। अर्थात यथा शिखा मयूराणाम् इयं स्थितिः वर्तते। वस्तुतः शृङ्गोन्नतिम् आधारीकृत्य ज्योतिषशास्त्रे विशदविवेचनं वर्तते, वर्णनं वर्तते संहितादिषु ग्रन्थेषु। अर्थात चन्द्रस्य कः शृङ्गः चेत् उन्नतः स्यात् तर्हि किं फलं भविष्यति, कः शृङ्गः न्यूनतः स्यात् या न्यूनं स्यात् तर्हि किं फलं भविष्यति। अनेन प्रकारेण तत्र संहिताग्रन्थेषु वा बृहत्संहितायाम् आचार्य वाराहमिहिरेण उक्तं यत् उदङ्गुन्नतं शुभकरः दक्षिणोन्नतो न शुभः। चेत् उदगशृङ्गः उन्नतः स्यात् तर्हि एव शुभकरो भवति चन्द्रः, एवञ्च पदार्थादिषु समर्घत्वं भजते। चेत् दक्षिणशृङ्गः उन्नतः स्यात् तर्हि जनानां कृते तु अशुभकरो भवति। सः चन्द्रस्पष्टे तत्र चन्द्रस्पष्टे अपि विशेषसंस्कारं विवेचितवान्। अस्य ग्रन्थस्योपरि भट्टोत्पलं टीकां कृतवान्। यथा केचिद् विद्वांसः मानससंज्ञकस्य सिद्धान्तग्रन्थस्य अपि उल्लेखं मुञ्जालस्य ग्रन्थरूपेण कुर्वन्ति। वस्तुतः आचार्यमुञ्जालः ज्योतिषशास्त्रे विशिष्टस्थानं प्राप्तवान्। अतः आर्यभट्टद्वितीयस्य परिचयः मया अत्र समुपस्थाप्यते। अतः अस्मिन्नेव क्रमे आचार्य आर्यभट्टद्वितीयस्य सम्बन्धे यदा विचार्यते तदा आर्यभट्टद्वितीयोऽपि गणितज्योतिषे निष्णातः आचार्यः आसीत्। अस्य स्थितिः ब्रह्मगुप्तभास्कराचार्ययोः मध्ये अभवत्। ऐतिहासिकाः तमार्यभट्टं द्वितीयम् आर्यभट्टम् उक्तवन्तः। भास्कराचार्यः तस्य दृक्काणसिद्धान्तं स्मरन्ति वा स्मरति। अनेन इदं ज्ञायते यत् आर्यभट्टद्वितीयः
भास्कराचार्यात् पूर्वम् एव अभवत्। वस्तुतः दृक्काण सिद्धांत संबंधे अत्र आचार्य भास्करेण किंचित स्फुटयति यत् क्षेत्राणां स्थूलत्वात् स्थूला उदया भवन्ति राशीणां सूक्ष्मार्थी होराणां कुर्यात् दृक्काणानां वा। अतः आर्यभट्टः स्वकीये ग्रन्थे महासिद्धान्ते कथयति यत् विविध खगां पाटी कुट्टक बीजादि दृष्टांत शास्त्रेण आर्यभट्टेन क्रियते सिद्धांतो रुचिर आर्याभिः। अर्थात आर्यभट्टः स्वग्रंथम आर्या छंदसा कृतवान्। तत्र विविध खगागम पाटी गणित कुट्टक बीजगणितादि विषयान् प्रतिपादितवान्। अत्र चेत् आर्यभट्ट द्वितीयस्य काले यदा विचार्यते वा स्थिति प्रसंगे यदा विचार्यते तदा आर्यभट्ट द्वितीयस्य स्थितिकालः 5सप्तत्यधिक-800 शकाब्दं शंकर बालकृष्ण दीक्षितेन उक्तमस्ति यत् तत्र सुधाकर द्विवेदी महोदयः आर्यभट्ट द्वितीयस्य महासिद्धान्तग्रन्थं सम्पादितवान्। तस्य ग्रन्थस्य भूमिकायां स लिखितवान् यत् भास्कराचार्यः आर्यभट्टस्य स्वग्रन्थे दृक्काणोदयस्य चर्चा कृतवान्। किन्तु सः आर्यभट्टः प्रथमः न भवितुमर्हति, यतोहि आर्यभट्टप्रथमस्य ग्रन्थे दृक्काणोदयः प्रतिपादितः नास्ति। आर्यभट्टद्वितीयः स्वग्रन्थे महासिद्धान्ते दृक्काणोदयं प्रतिपादितवान्। अतः महासिद्धान्तस्य रचयिता आर्यभट्टद्वितीयः भास्कराचार्यात् पूर्वम् अभवत्। अपरतः आर्यभट्टः द्वितीयः ब्रह्मगुप्तात् पश्चादेव अभवत्, यतोहि ब्रह्मगुप्तः आर्यभट्टस्य येषां विचाराणां खण्डनं कृतवान्। आर्यभट्टद्वितीयस्य ग्रन्थे तानि तत्त्वानि परिष्कृतानि सन्ति। अनेन ज्ञायते यत् आर्यभट्टद्वितीयः ब्रह्मगुप्तात् पश्चाद्वर्ती वर्तते। तत्र महासिद्धान्तग्रन्थस्य प्रतिपाद्यविषयाः के सन्ति? तत्र महासिद्धान्ते आर्यभट्टः अयनचलन तत्र सप्तर्षीणां गतिः तत्र संख्यालेखनपद्धति एका नवीना पद्धति प्रतिपादितवान्। चेत् अत्र विचार्यते यदि संक्षेपेण वा आलेखमाध्यमेन तथा इदं स्वरूपं समायाति। पश्यन्तु तावत् अयनचलनं सप्तर्षीणां गतिः संख्यालेखनस्य कटपयादिरीतिः। तत्र अयनचलनं किं वर्तते? महासिद्धान्तग्रन्थस्य मध्यमाध्याये सः अयनबिन्दुं ग्रहरूपेण स्वीकरोति। तदनुसारं कल्पभगणसंख्या 5, 7, 8, 1, 5, 9 भवति। अनेन अयनबिन्दोः वार्षिकी गतिः 3सप्तत्यधिक-100 विकला भवति। किन्तु स्पष्टाधिकारेण अस्य मतस्य पुष्टिर् न भवति। अतः तेन प्रतिपादित गति चेत् गति विषये विचार्यते तदा इदं स्वरूपं भवति यत् अधुनापि गणितमिदं स्थूलः वर्तते। पुनः सप्तर्षीणां गते अपि वर्णनं वर्तते। आर्यभट्टद्वितीयस्य मतानुसारं सप्तर्षयः एकस्मिन् नक्षत्रे 100 वर्षं यावत् तिष्ठन्ति। सः इदमपि कथयति यत् अस्य सिद्धान्तस्य स्थापना पराशरस्य सिद्धान्तस्य स्थापना च तत्र कलिकालस्य प्रारम्भिककाले एव अभवत्। अस्य गणना वेददृशा अपि वक्तुं शक्यते यत् शुद्धा वर्तते, उक्तं च वर्तते। एतत् सिद्धान्तद्वयमीश ध्याते कलौ युगे जातं स्वस्थाने दृक्तुल्या अनेन खेटा स्फुटाः कार्या। तत्र पराशर मताध्यायः द्वितीयाध्याये इदं वर्तते। अर्थात् आर्यभट्टद्वितीयस्य पराशरस्य च सिद्धान्तौ कलियुगस्य प्रारम्भकाले एव अभवताम्। एतयोः साहाय्येन ग्रहादिकाः स्पष्टतया ज्ञाताः भवन्ति। अत्र संख्यालेखनपद्धतौ किञ्चित् विशिष्टता वर्तते। का वर्तते तत्र विशिष्टता? आर्यभट्टद्वितीयः स्वग्रन्थे वर्णैः अङ्काः प्रदर्शिताः सन्ति।
अस्य पद्धतिः आर्यभट्टप्रथमपेक्षया सरला वर्तते। अस्य संज्ञा कटपयादि वर्तते। अत्र ट प अ य इत्यादि अक्षराणि एकस्य वाचकानि सन्ति। ख ठ फ र अक्षराणि द्विसंख्या कथयति। य न वर्णौ शून्याय भवतः। ग्रंथस्य मध्यमाध्याये आर्यभट्टः कथयति यत् रूपात् कटपय पूर्वा वर्णा वर्णक्रमाद् भवत्यङ्काः। य नौ शून्य प्रथमाथ आ द्वे द्वे ये तृतीयाथे। अर्थात कटपय वर्णाः एक अंकस्य वाचकाः सन्ति। अंकाः वर्णक्रमानुसारं भवन्ति। अनेनैव प्रकारेण य न वर्णौ शून्यस्य वाचकौ स्तः। संख्या तत्र संख्यार्थं वर्णानां लेखनं वामतो भवति। वर्णेषु अ इ उ प्रभृति स्वराणां मात्राणां च प्रयोगः न किञ्चित् वैशिष्ट्यं जनयति। तेषां प्रयोगः उच्चारणसौकर्यार्थं भवति। कटपयादि पद्धतिः संक्षेपेण एवं ज्ञातुं शक्यते। पश्यन्तु तावत् आलेख्येऽस्मिन् क ट प य एतेषां कृते एकसंख्या व्यवह्रियते वा अनेन एक अवबुध्यते। पुनः ख ठ फ र इत्यनेन द्वय अवबुध्यते। ततः ग ड ब ल इत्यनेन त्रि अवबुध्यते। पुनः घ ढ भ व इत्यनेन चतुः ज्ञायते। पुनः ञ ङ म ष ञ ण म ष इत्यनेन पञ्च अवबुध्यते। तथा च त श इत्यनेन षड् अवबुध्यते। छ थ श इत्यनेन सप्त अवबुध्यते। पुनश्च ज द इत्यनेन अष्ट झ ध इत्यनेन नौ य न इत्युक्ते शून्य अवबुध्यते। तत्र कीदृशं वर्तते ग्रन्थस्यास्य कलेवरम्। वस्तुतः कलेवरम् इत्यनेन पदेन स्वरूपं ज्ञायते। यत् कीदृशं वर्तते ग्रन्थस्य स्वरूपं। महासिद्धान्तग्रन्थे 18 अध्यायाः अधिकाराः वसन्ति निवसन्ति च। ग्रन्थोऽयं 25 आर्यासु निबद्धोऽस्ति। प्रारम्भतः त्रयोदशानाम् अध्यायानां नामकरणं सूर्यसिद्धान्तानुसारम् एव वर्तते। यथा मध्यमाधिकारः, स्पष्टाधिकारः, त्रिप्रश्नाधिकारः, चंद्रग्रहणाधिकारः, सूर्यग्रहणाधिकारः इत्यादयः अधिकाराः सन्ति। द्वितीय अध्यायस्य नाम पराशरमताध्यायः वर्तते। यत् तेभ्यः पृथक् वर्तते। चतुर्दशाध्यायः एवं सन्ति। पश्यन्तु तावत् आलेख्येऽस्मिन्। महासिद्धान्ते 14 अध्यायः गोलाध्यायः। 15 पाटीगणितं क्षेत्रफल घनफलादि अध्यायः। 16 यः खलु अध्यायः वर्तते तद् वर्तते भुवनकोश प्रश्नोत्तराध्यायः। वस्तुतः गोलाध्याये गोलीये वा गोले प्रतिपादितानां विषयाणां वर्णनं वर्तते। एवञ्च पाटीगणिते क्षेत्रफल घनफलादीनां वर्णनं वर्तते। अनेनैव प्रकारेण प्रश्नोत्तराध्याये वा भुवनकोशे भुवने ये 14 भुवनानि सन्ति तेषाम् अपि वर्णनं वर्तते। एवञ्च प्रश्नोत्तराध्याये विविधप्रश्नानां उत्तराः अपि दत्ताः सन्ति। यथा सिद्धान्तस्य इदमेव लक्षणं वर्तते यत् प्रश्नास्तथा शोत्तरा भूदिष्ण्यग्रह संस्थितेश्च कथनं यन्त्रादि यत्र उच्यते सिद्धान्तः स उदाहृतोऽत्र गणितस्कन्धप्रबन्धे बुधैः। अतः प्रश्नानां चेत् उत्तराः न सन्ति वा उत्तराणि न सन्ति तदा सिद्धान्तस्य सिद्धान्तत्वं परिभ्रष्टो भवति। अतः 16 अध्याये प्रश्नाः शोत्तराः सन्ति। यः खलु 17 अध्यायः वर्तते स तु प्रश्नोत्तराध्यायः। 18 अध्यायः यः खलु वर्तते तद् वर्तते कुट्टकाध्यायः। तत्र गोलाध्याये के च विषयाः सन्ति अस्य अनुशीलनम् अत्र मया क्रियते। तत्र अस्मिन्नेव 11 श्लोकपर्यन्तं पाटीगणितं वर्तते वा पाटीगणितस्य वर्णनं वर्तते। अग्रेषु श्लोकेषु
भूगोलस्य निरूपणं वर्तते यत् भूगोलस्य कीदृशं स्वरूपं वर्तते, भूगोलस्य का स्थितिः वर्तते अस्मिन् ब्रह्माण्डे, वा केन प्रकारेण अस्य परिणाममानं कीदृशं वर्तते, अस्य स्वरूपं केन प्रकारेण प्रतिभाति, कियन्मिते अक्षांशे केषां केषां स्थितिः केन प्रकारेण वर्तते इत्यादिकानां विविधविषयाणां विस्तृत आलोडनं वर्तते अस्मिन्नेव अध्याये। अन्तमेषु तत्र 32 श्लोकेषु अहर्गण ग्रहाणां मध्यमा गतिः इत्यादिकानां विशदविवेचनं वर्तते। तत्र 15 अध्याये 20+100 आर्याछन्दांसि पाटीगणितं, क्षेत्रफलं, घनफलादिकानां वर्णनं वर्तते। तत्र पाटीगणिते वर्गवर्गमूल घनघनमूलादिकानां वर्णनं वर्तते। क्षेत्रफले वृत्तस्य क्षेत्रफलं, भूमेः क्षेत्रफलम् इत्यादिकानां वर्णनं वर्तते। घनफलादिषु अनेनैव प्रकारेण गणितादिकानां वर्णनं विशद वर्तते। तत्र भुवनकोश प्रश्नोत्तराध्यायः। अत्र भुवनकोश प्रश्नोत्तराध्याये खगोलस्य निरूपणं वर्तते सर्वप्रथमः। अर्थात खगोलस्य का स्थितिः वर्तते, कीदृशं स्वरूपं वर्तते, अर्थात कः तु खगोलस्य गर्भे वर्तते, कस्तु अपरकक्षायां वर्तते या ऊर्ध्वतमा वर्तते। अनेन प्रकारेण स्वर्लोकादि लोकनिरूपणम् अर्थात स्वर्लोक, भूवर्लोक, स्वर्लोक, महर्लोक, जनलोक, तपोलोक, सत्यलोक इत्यादिकाः सप्तलोकानां स्थितिः का वर्तते, केन प्रकारेण ब्रह्माण्डे एतत् सर्वं तिष्ठन्ति। पुनः भूगोलवर्णनं। भूगोलवर्णनाध्याये भूगोलस्य कीदृशं स्वरूपं वर्तते, भूगोले कानि कानि च तत्त्वानि समावेशितानि भवन्ति, एतेषां प्रश्नानामपि वर्णनं वर्तते। तत्र प्रश्नोत्तराध्यायः। प्रश्नोत्तराध्याये ग्रहाणां मध्यमा गति निरूपणं वर्तते। अर्थात ग्रहाणां मध्यमा गतिः इत्यस्य ज्ञानं केन प्रकारेण भवेत्, मध्यमा गतौ कानि कानि च तत्त्वानि सन्ति। वस्तुतः ग्रहाणाम् अष्टविधगतयः सन्ति, यथा आचार्यैः प्रतिपादितं वर्तते अग्रिम सूर्यसिद्धान्तेपि, यत् वक्रातिवक्रा कुटिला मंदा मंदतराशमा तथा शीघ्रतरा शीघ्र ग्रहाणाम् अष्टधा गतिः। अनेन प्रकारेण ग्रहाणाम् अष्टधा गत्यादीनां निरूपणं वर्तते। तेषु गतिषु वस्तुतः पञ्चगतयः मुख्यत्वेन ज्योतिषशास्त्रे व्यवहारे आगच्छन्ति। के च सन्ति ते गतयः, पश्यन्तु तावत् यत् तथा शीघ्रतरा शीघ्रा मंदा मंदतरासमा ऋजुति पंचधा गेया या वक्रा सति वग्रगा इत्यनेन प्रकारेण भगवन् सूर्येण सूर्यसिद्धान्ते उक्तं गति विषये। पुनः वर्तते कुट्टकाध्यायः। 18 यः खलु अध्यायः वर्तते कुट्टक संबंधी विचारः। कुट्टक गणितस्तु गणिते एव महान स्थानं भजते। कुट्टक गणितं विना प्रायशः समेषां जटिल प्रश्नानाम् उत्तरं नैव ज्ञातुं शक्यते। अतः कुट्टक गणितस्य अध्ययनम् अवश्यमेव कर्तव्यम्। अतः कुट्टक गणितस्य विशेष वर्णनम् अस्मिन्नेव ग्रन्थे प्राप्यते। एवं महासिद्धान्ते आर्यभट्टद्वितीयः ज्योतिषशास्त्रं प्रतिपादितवान्। अतः आर्यभट्टद्वितीयः मुञ्जालः वस्तुतः आचार्याः ज्योतिषशास्त्रे अद्वितीयः गणकाः आसन्। अतः का वर्तते, पुनः संक्षेपेण चेत् अध्ययनं क्रियते यत् पाठस्यास्य का वर्तते सारांशिका, केन प्रकारेण सारांशरूपेण ग्रन्थस्यास्य अध्ययनं कर्तुं शक्यते। तदा इत्थं वक्तुं शक्यते यत् आचार्यमुञ्जालः ज्योतिषक्षेत्रे वा ज्योतिषजगति अद्वितीयं स्थानं प्राप्तवान्। सः लघुमानससंज्ञककरणग्रन्थस्य प्रणेता आसीत्। ग्रन्थोऽयम् अधिकार, अस्पष्टाधिकार प्रभृति 8 प्रकारेषु विभक्तोऽस्ति। सः भारद्वाजगोत्रीयः आसीत्। अनेनैव प्रकारेण अयनांशनिरूपणस्य विशिष्टं योगदानं वर्तते। अस्य प्रतिपाद्यविषयः गणितशास्त्रमासीत्, किन्तु ग्रन्थस्य प्रतिपाद्यशैली सुगम रोचका तत्र रोचका च वर्तते। अस्मिन् पाठे वर्णितः अपरः विद्वान् आर्यभट्टद्वितीयः वर्तते। सः महासिद्धान्तग्रन्थस्य रचयिता आसीत्। सः महान् गणितज्ञः आसीत्। सः आर्यभट्टप्रथमस्य सिद्धान्तेषु अनेक
उपकाराणि कृतवान्। अनेन प्रकारेण तेन अकटपयादि पद्धति तेन प्रतिपादिता या पद्धति वर्तते, अकटपयादि पद्धति वर्तते। अनेन प्रकारेण पाठस्यास्य अध्ययनेन अनयोः आचार्योः ज्ञाने कुशलता वा दक्षता भवति। अनेन प्रकारेण पाठस्य परिपूर्तिर्भवति परिपूर्तिमेति इत्युक्त्वा प्रणमामि विरमामि। जयतु संस्कृतं, जयतु भारतम्।